सर्वप्रथमं संस्कृतसाहित्यस्य वैशिष्ट्यं किं वर्तते इत्यस्य जिज्ञासायां समे महानुभावाः प्रतिपादयन्ति कथयन्ति वा यत् संस्कृतसाहित्यस्य पुरातनगाथा या खलु वर्तते तां गाथाम् अधिकृत्य अहमपि किञ्चित् प्रतिपादयितुं कामये। यत् खलु संस्कृतसाहित्यस्य संस्कृतशास्त्रस्य संस्कृतशास्त्रीयज्ञानस्य इदं तावत् वैशिष्ट्यम् इदं तावत् वैदुष्यम् इदं तावत् वैलक्षण्यम् एतादृशं वर्तते यत् तावत्कालपर्यन्तं संस्कृतसाहित्ये वैदुष्यं सूर्योदयादारभ्य सूर्यास्तपर्यन्तं सर्वे महानुभावाः कथयन्ति प्रतिपादयन्ति विचारयन्ति वा यत् यावत्कालपर्यन्तं संस्कृतभाषायाः प्रसारः संस्कृतभाषायाः विकासः संस्कृतभाषायाः उन्नतिर्वा न भवेत् न तावत्कालपर्यन्तं कस्यापि देशस्य भारतवर्षस्य नेपालस्य वा सर्वत्र विकासः नैव सम्भवति। अत एव अहमपि तमेव पक्षं स्वीकृत्य किञ्चित् वक्तुं कामये यत् संस्कृतसाहित्यविकासमन्तरा न हि कस्यापि विकासः सम्भवति। संस्कृतं तावत्कालपर्यन्तम् अस्मिन् देशे संतिष्ठेत वा यावत्कालपर्यन्तं सूर्योदयादारभ्य सूर्यास्तपर्यन्तं संस्कृतसाहित्यम् अद्भुत काव्यकलाकौशलम् अद्भुत विचार वैदुष्यं सम्भवेत्। कथन्तु इयं यत् व्याजस्वीकृतसेवया विधिरभूत् अग्रेसर श्रीमतां तेषां कोऽपि चित्रघटना नैतावता श्रूयते। अतः परं यत् संस्कृतसाहित्यस्य शास्त्रे अस्मिन् संसारे अस्मिन् भारते नेपाले वा कविकुलकमलदिवाकरस्य कालिदासस्य वैदुष्यं कालिदासस्य वैचित्र्यं कालिदासस्य वैलक्षण्यं सर्वतोभावेन समे महानुभावाः जानन्ति। तस्याशयं बोद्धुं सर्वे महानुभावाः शक्ष्यन्ति कथयन्ति वा प्रतिपादयन्ति वा यत् कविकुलकमलदिवाकरस्य कालिदासस्य वैशिष्ट्यं यत् संस्कृतसाहित्ये किमधिकं वर्तते। एकातपत्रं जगतः प्रभुत्वं नवं वयःकान्तमिदं वपुश्च अल्पस्य हेतोर्बहुहातुमिच्छं विचारमूढप्रतिभासि मे त्वम्। अयं खलु संवादः रघुवंशमहाकाव्ये नितराम् अत्यन्तविलक्षणरूपं कालिदासेन प्रतिपादितं यत् इयं वै मञ्जूषा बुधजनविभूषा वरधरा रसद्विद्वद्व्याख्या निजसुमतिमाख्यापयति जा सदा विद्वद्वृन्दैः सुममिव मिलिन्दैरविरतं प्रसादार्थे भव्या कृतिरिव सुनव्या विजयते। यतो हि अस्य शास्त्रस्य वैलक्षण्यं
अस्य शास्त्रस्य वैदुष्यं यत् महता विदुषा महता पंडितेन महता कविकुलकमलदिवाकरेण प्रतिपादितं व्यलेखिवा तदेव वचनम् अहं प्रतिपादयितुं कामये। अतः परम इत्थं प्रतिपादयितुं कामये यत् किम् ॐ नमः शिवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते श्रीकृष्णाय। यत् व्याख्यानतो विशेष प्रतिपत्तिः नैसन्देहादलक्षणं। व्याख्यानेन प्रतिपादनेन कस्यापि साहित्यस्य नितरां वैचित्र्यम् अवश्यमेव समागच्छति। यत् किमस्ति एकातपत्रं जगतः प्रभुत्वं नवं वयः कान्तमिदं वपुश्च अल्पस्य हेतोर्बहुहातुमिच्छं विचारमूढः प्रतिभासि मे त्वं। महता कालिदासेन इदं खलु पद्यं व्यारसि। तेनैव पद्येन तदेव पद्यम् आधारीकृत्य अहं किञ्चित् वक्तुं कामये। अहं किञ्चित् वक्तुं व्याख्यातुं वा प्रतिपादयितुं कामये। यत्र इयं वैदुष्यं संस्कृतसाहित्यस्य नव्यन्यायशास्त्रस्य वेदान्तस्य वा यत् प्रतिपादयन्ति विद्वांसः तमेव पक्षम् अहमपि प्रतिपादयितुं कामये। कथं यत् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वैदुष्यं प्रतिपादयति कथयति वा यत् इयं वै मञ्जूषा बुधजनविभूषा वरधरा लसद्विद्वद्व्याख्या निजसुमतिमाख्यापयति या श्रुता विद्वद्वृन्दै सुममिव मिलिन्दैरविरतं प्रसादात्ते भव्या कृतिरिव सुनव्या विजयते। माता कालिदासेन विदुषा प्रकाण्डपण्डितेन इदं तावत् श्लोकादिकं काव्यं तत्र वर्तते। यत् संस्कृतसाहित्यस्य विकासः यावत्कालपर्यन्तं न स्यात् तावत्कालपर्यन्तं कस्यापि भाषायाः कस्यापि शास्त्रस्य कस्यापि व्याख्यायाः विकासः नैव भवितुमर्हति। इत्येव तं पक्षं विचित्य तं पक्षं विलोक्य तमेव पक्षम् आधारीकृत्य अहमपि किञ्चित् वक्तुं प्रतिपादयामि। अतः केनापि महता केनापि विदुषा केनापि पण्डितप्रवरेण तं पक्षम् आधारीकृत्य सर्वे विद्वांसः सर्वे महान्तः सर्वे ये केचन महानुभावाः छात्रनिवासाश्च प्रतिपादयन्ति तदेव वस्तुतत्त्वं प्रतिपादयितुम् अहमपि समुद्यता वर्ते। तेन हेतुना अहं किञ्चित् वक्तुं कामये किञ्चित् वक्तुं प्रतिपादये यत् तत्र संस्कृतसाहित्यस्य विकासः कथं प्रादुर्भूतः संस्कृतसाहित्यस्य कथं विकासः प्राभवत् संस्कृतसाहित्यं कथं विकासताम् प्रतिपादयत्। अतः अनेन प्रकारेण अनेन प्रतिपादनेन
विद्वांसः यत् कथयन्ति तमेव कथनम् अहमपि प्रतिपादयितुम् इच्छामि। प्रतिपादये च यत् भगवता श्रीकृष्णेन भगवता महेश्वरेण भगवता संस्कृतव्याख्यानेन इत्थं कृतम्। अहमपि च तमेव पक्षं विचिन्त्य अहं किञ्चित् वक्तुं कामये। यत् यावत्कालपर्यन्तम् अस्मिन् भारते अस्मिन् नेपाले पशुपतिनाथक्षेत्रे भगवतः शङ्करस्य पशुपतिनाथस्य तमेव वैचित्र्यं व्याख्यानं सुतरां नितरां वा अहं प्रतिपादयामि। यत् किं वर्तते मुखे ते ताम्बूलं नयनयुगले कज्जलकला ललाटे काश्मीरं विलसति गले मौक्तिकलता सुरं काञ्ची साटी ऋतुकटितटे हाटकमयी भजामस्त्वां गौरीं नगपतिकिशोरी मविरतम्। अनेन हेतुना एतावता प्रबन्धेन एतावता वैचित्र्येण एतावता कार्यकारणभावेन संस्कृतसाहित्यं कविकुलकमलदिवाकरः कालिदासः इत्थम् अवोचत्। यत् एतादृशं तत्प्रतिपादनं वर्तते। अनेन हेतुना अनेन कारणेन कालिदासः अन्यः कविः वा तत्शास्त्रस्य विचारेण तत्शास्त्रस्य विलोचनेन तत्शास्त्रस्य प्रतिपादनेन सर्वे महानुभावाः समुचिता सन्तुष्टन्ते। सर्वे महानुभावाः इदं प्रतिपादयन्ति। सर्वे विद्वांसः इदमेव पक्षं स्वीकृत्य तदेव प्रतिपादयितुं समुचिताः समुतिष्ठन्ते।